कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणिने नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिविविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सर्वाय नमः। ॐ भवाय नमः। ॐ त्रिलोकेशाय नमः। ॐ शितिकण्ठाय नमः। ॐ शिवप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामाख्य नमः। ॐ अन्धसुरसूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाख्याय नमः। ॐ कलिकलाय नमः। ॐ कृपानिधाय नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ मृगफणाय नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ भृशङ्गिणे नमः। ॐ वृषभारूढाय नमः। ॐ भस्मीदोलितविग्रहाय नमः। ॐ श्यामप्रियाय नमः। ॐ सुरमयाय नमः। ॐ त्रयमूर्तये नमः। ॐ अनीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमसुजानिलोचनाय नमः। ॐ हरीश नमः। ॐ यज्ञमाय नमः। ॐ सुमाय नमः। ॐ पञ्चपुत्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ गणपतये नमः। ॐ गिरीशाय नमः। ॐ अनघाय नमः। ॐ भुजगभूषणाय नमः। ॐ वर्गाय नमः। ॐ गिरिधन्वने नमः। ॐ गिरिप्रियाय नमः। ॐ कृतिवाससे नमः। ॐ पुरारताय नमः। ॐ भगवते नमः। ॐ प्रमथाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मदानवे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ मेमकेशाय नमः। ॐ आसनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपतये नमः। ॐ स्थाणवे नमः। ॐ अयबुध्नाय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनकात्मने नमः। ॐ सत्तिकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वत।